अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहार राज्यस्य सिवान नगरं गच्छति। पाटलिपुत्र गोरखपुर स्थलयोः मध्ये वन्दे भारत एक्सप्रेस इत्येतस्मै रेलयानसञ्चालनाय प्रदर्शयेत् असौ हरितं ध्वजम्। विद्युज्जल सम्बद्धानाम् अनेकासां परियोजनानामपि कुर्यात् शुभारम्भम्। ओडिशा प्रशासनस्य एकवर्षपूर्तिमालक्ष्य भुवनेश्वरनगरे अद्य आयोजितः स्यात् भव्यः समारोहः। प्रधानमन्त्री नरेन्द्र मोदी भूयोपि 618 कोटिमूल्यस्य विकासपरियोजनानां कुर्यात् तत्र उद्घाटनम् अथ शिलान्यासम्। जनसभामपि सम्बोधयेत् तत्र प्रधानमन्त्री। इस्राएल ईरान देशयोः मध्ये संघर्षः तीव्रतरः। संघर्षे संयुक्तराज्य अमेरिकायाः भूमिका निर्णये ट्रम्प इत्येतस्य संशयभावः। उक्तवान् सप्ताहद्वये गृहीष्यति निर्णयम्। ईरान देशेन कथितं तृतीयपक्षस्य हस्तक्षेपम् उद्दिश्य करिष्यते त्वरितं कार्याचरणम्। पञ्चवर्षानन्तरम् अद्य सिक्किमस्थलात् समारभते कैलाश मानसरोवर यात्रा। नाथुला क्षेत्रात् गच्छेत् श्रद्धालूनां प्रथमः समूहः। तीर्थयात्रिणां सुविधा सुरक्षां च ध्यात्वा प्रवर्तिताः सकलविधाः व्यवस्थाः। अन्ते तावत् अन्ताराष्ट्रिय योग दिवसम् आलक्ष्य देशे जगति च महान् उत्साहः। योगाभ्यासे एकत्रिताः जनाः प्रधानमन्त्रिणः मोदिनः उपस्थितौ। श्वः समारभेत विशाखापट्टनम् स्थले मुख्यः योगकार्यक्रमः। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहार ओडिशा राज्ययोः यात्रायां गच्छति। अत्र क्रमे प्रधानमन्त्री प्रथमं तावत् बिहार राज्यं गत्वा तत्र अनेकासां विकासपरियोजनानां शिलान्यासम् उद्घाटनं च कुर्यात्। अत्रान्तरे प्रधानमन्त्री तत्र सीवान स्थले नल नववैशाली देवरिया रेलपट्टिका परियोजनायाः शुभारम्भं कुर्यात्। सममेव पाटलिपुत्र गोरखपुर स्थलयोः मध्ये वन्दे भारत एक्सप्रेस इत्येतस्मै रेलयानसञ्चालनाय हरितं ध्वजम् अपि प्रदर्शयेत्। युगपदेव असौ तत्र राज्ये विद्युज्जल सम्बद्धानाम् अनेकासां परियोजनानाम् अपि कुर्यात् शुभारम्भम्। ध्येयं यत् प्रधानमन्त्रिणः बिहार यात्रामुद्दिश्य तत्र वासिनः उत्साहिताः सन्ति। ओडिशा प्रशासनस्य एकवर्षपूर्तिमालक्ष्य भुवनेश्वरनगरे अद्य भव्यः समारोहः आयोजितः स्यात्। प्रधानमन्त्री नरेन्द्र मोदी भूयोपि 618 कोटिमूल्यस्य विकासपरियोजनानाम् उद्घाटनम् अथ शिलान्यासं तत्र कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी तत्र राज्ये जनसभामपि सम्बोधयेत्। सांस्कृतिकपर्यटनस्य संवर्धनाय बारापुत्र ऐतिहासिक ग्रामयोजना इत्येतस्य उपक्रमस्य शुभारम्भः अपि भविष्यति। देशत्रयस्य सफलां यात्रां सम्पाद्य प्रधानमन्त्री नरेन्द्र मोदी स्वदेशं प्रत्यावर्तितवान्। प्रधानमन्त्रिणः एषा यात्रा विभिन्नदृष्ट्या ऐतिहासिकी आसीत्। एतस्याः यात्रायाः प्रथमे चरणे प्रधानमन्त्री नरेन्द्र मोदी साइप्रस् गणराज्यस्य यात्रां कृतवान्, या हि खलु गते दशकावधौ कस्यापि भारतीय प्रधानमन्त्रिणः प्रथमा यात्रा अवर्तत। तत्रैव यात्रायाः द्वितीये चरणे प्रधानमन्त्रिणः केनडादेशस्य यात्रा अतीव अद्भुता सफला च अवर्तत। स्वीये केनडादेशस्य यात्रावधौ प्रधानमन्त्री मोदी G7 इत्याख्ये शिखरसम्मेलने ऊर्जा सुरक्षा प्रौद्योगिकी नवाचार सन्निभे वैश्विकसन्दर्भे प्रमुखप्रकरणेषु सार्थां चर्चां कृतवान्। तावत् यात्रायाः अन्तिमे चरणे प्रधानमन्त्री नरेन्द्र मोदी यूरोपीयदेशस्य क्रोयेशिया इत्येतस्य यात्रां कृतवान्। द्वयोः देशयोः द्विपक्षीयसम्बन्धान् आलक्ष्य एषा यात्रा स्वीकारात्मिकी आसीत् इत्यवधेयम्। QS वर्ल्ड यूनिवर्सिटी रैंकिंग इत्याख्ये वैश्विकस्तरीये शिक्षाक्षेत्रीये मानाङ्के अग्रिमवर्षाय भारतीयसंस्थानैः प्रथमं तावत् अतीव उत्कृष्टं प्रदर्शनं कृतम्। एतदनु एतस्मिन् मानाङ्के 54 भारतीयसंस्थानानि स्थानं प्राप्तवन्ति। गते वर्षे एतस्मिन् मानाङ्के 46 भारतीयसंस्थानानि समाहितानि आसन्।
एवं भारतस्य शिक्षातन्त्रं G20 इत्येतेषु देशेषु सर्वाधिक तीव्रगत्या विकासं प्राप्तवत्। शिक्षातन्त्रं च संवृत्तं जातम्। ध्येयं यत् QS वर्ल्ड यूनिवर्सिटी इति मानाङ्के संयुक्तराज्य अमेरिका, ब्रिटेन, चीन देशानाम् अनन्तरं सर्वाधिकसंख्यायां भारतीयसंस्थानानि समाहितानि सन्ति। तावत् प्रकाशिते एतस्मिन् मानाङ्के IIT दिल्ली स्थितं संस्थानं सर्वाधिकम् उत्कृष्टं प्रदर्शनं कुर्वत् 23% स्थानं प्राप्तवत्। इत्थं संस्थानमेतत् जगतः शीर्षेषु 25% विश्वविद्यालयेषु सम्मिलितं जातम्। ध्यानास्पदमस्ति यद् विगते दशके शिक्षाक्षेत्रीये विश्वमानाङ्के भारतेन 5 गुणान्विता वृद्धिः प्राप्ता अस्ति। QS वर्ल्ड यूनिवर्सिटी रैंकिंग 20-26 इत्याख्यं मानाङ्कानुगुणं भारतीयसंस्थानैः प्रथमं तावत् सर्वाधिकम् उत्कृष्टं प्रदर्शनं समाचरितम्। अथ प्रथमं तावत् 54 भारतीयसंस्थानैः मानाङ्के स्थानं प्राप्तम्। एतद् निध्याय प्रधानमन्त्री नरेन्द्र मोदी प्रसन्नतां प्रकटितवान्। असौ सामाजिके सञ्जालपटले X इत्यत्र लिखितवान् यत् QS वर्ल्ड यूनिवर्सिटी रैंकिंग 20-26 इत्येतेन अस्माकं शिक्षाक्षेत्राय अतीव महत्वपूर्णा सूचना प्रकाशिता। अस्माकं प्रशासनं भारतस्य यूनां लाभार्थम् अनुसन्धान नवाचार पारिस्थितिकी तन्त्रम् अग्रे वर्धयितुं प्रतिबद्धमस्ति। तावत् केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः जयपुरे स्थिते एकस्मिन् प्रशासनेतर विश्वविद्यालये भारतीय शिक्षा प्रणालीं नवाचारम् अथ राष्ट्रिय शिक्षा नीतिमालक्ष्य निजविचारान् संविभाजितवान्। धर्मेन्द्र प्रधानः QS वर्ल्ड यूनिवर्सिटी रैंकिंग इत्याख्ये मानाङ्के भारतीयोच्च शिक्षण संस्थानाम् उत्कृष्ट प्रदर्शनीम् अवलम्ब्य प्रसन्नतां प्रकटितवान्। असौ कथितवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे शिक्षा क्षेत्रे अनेके नवाचाराः सम्पादिताः सन्ति। राष्ट्रीय शिक्षा नीति 2020 आज देश में फुल फोर्स से इम्प्लीमेंट होना शुरू हुआ है और उसके अच्छे प्रतिफलन भी आने लगा है। अभी जो बीते काल ग्लोबल रैंकिंग की जो एक नई मानक आई है QS रैंकिंग की, इस बार 2026 की रैंकिंग की रिजल्ट आई है। उसमें भारत की 54 इंस्टीट्यूशंस 54 इंस्टीट्यूशन पहली बार 500 की कैटेगरी में आए हैं, ग्लोबल 500 की कैटेगरी में आए हैं। 2014 में इसकी संख्या सिर्फ 11 था। पिछले 10 साल में एक लंबी छलांग 11 से 54 की एक लंबी छलांग हुई है। मैं भारत की एकेडमिया को बहुत आभार प्रकट करता हूं इस उपलब्धि के लिए। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः त्रिदिनात्मिकीं यात्रामुद्दिश्य गतदिने देहरादून नगरं प्राप्तवती। तत्र तदीयं स्वागतं सुरक्षां च ध्यात्वा व्यवस्थाः सुदृढाः कृताः सन्ति। तावत् अद्य राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः जन्मदिनमपि अस्ति। दिनमिदमुपलक्ष्य राष्ट्रपतिः देहरादूनवासिभ्यः उपहारं प्रदद्यात्। एतदनु राष्ट्रपतिः देहरादून नगरे स्थितं राष्ट्रपतिनिकेतनं जनतायाः कृते उद्घाटयेत्। सहैव असौ राष्ट्रपति तपोवनस्य राष्ट्रपत्युद्यानस्य अपि शिलान्यासं कुर्यात्। अत्रान्तरे राष्ट्रपतिवर्या जयपुरमार्गस्थिते प्राचीन शिवमन्दिरे दर्शनमपि कुर्यात्। युगपदेव असौ देहरादून नगरे स्थितं राष्ट्रिय दृष्टि दिव्यांगजन शक्तीकरण संस्थानमपि गच्छेत्। There are many achievers of this school. राष्ट्रपति मैडम के आने के बाद इसमें और मोटिवेशन मिलेगी आगे काम करने के लिए, ताकि दिव्यांगजनों का सशक्तिकरण हो। केन्द्रीय संस्कृति पर्यटन मंत्री गजेन्द्र सिंह शेखावतः उक्तवान् यत् जम्मू कश्मीरे पर्यटन संदर्भे अनुकूल दिनानि शीघ्रं प्रत्यावर्तिष्यन्ते। असौ कथितवान् यत् गते वर्षत्रये यथा उपत्यकायां पर्यटने वृद्धिः दृष्टिङ्गता, एतत् दर्शयति यत् कश्मीरे स्थितिः सामान्या जायमाना अस्ति। शेखावतः उक्तवान् यत् 70+300 अपाकरणानन्तरं पर्यटकसंख्यायाम् ऐतिहासिकी वृद्धिः अवलोकिता। अत्रान्तरे केन्द्रीय संस्कृति पर्यटन मंत्री सविश्वासं कथितवान् यत् अग्रिमे एकस्मिन् मासे उपत्यकायां पुनः तथैव पर्यटक गतिविधयः अवलोकिताः भविष्यन्ति।
वापस अच्छे दिन लौटेंगे, क्योंकि टूरिज़्म के ने जिस तरह से पिछले 2-3 साल में जिस तरह का उछाल देखा था, कश्मीर में शांति बहाल होने के बाद में, कश्मीर के धारा 370 हटने के बाद में जिस तरह की परिस्थितियां यहाँ बनी थी, करोड़ों की संख्या में टूरिस्ट यहाँ आ रहा था, उस पर निश्चित उसके कारण से विराम लगा है। लेकिन पिछले 2 महीने में वापस 1.5 महीने में जिस तरह से रिकवरी हुई है, जी सर, मुझे लगता है कि अगले 1 महीने में वापस पुरानी परिस्थितियां लौटेंगी और अब की बार दिसंबर तक आते आते हम सब लोग मिलकर के, राज्य की सरकार भी और देश की सरकार भी, इसके लिए प्रयास कर रहे हैं। कल माननीय मुख्यमंत्री जी से भी इस पर विस्तार से चर्चा हुई है और राज्य सरकार के हर इनिशिएटिव में भारत सरकार उसका सहयोग करे। इरान इस्राएल देशयोः मध्ये प्रवर्तमाने संघर्षमध्ये इरान देशे निवसतां भारतीय नागरिकाणां सुरक्षामालक्ष्य भारत प्रशासनम् ऑपरेशन सिन्धु इत्याख्यं विशेषाभियानं सञ्चालयति। एतस्य अभियानस्य अन्तर्गतं प्रभूतसंख्यायाम् इरान देशे निरुद्धाः भारतीय छात्राः सुरक्षितं नवदिल्लीं प्रापिताः। एतेषु जम्मूकश्मीरस्य 90 छात्राः अथ 10,100 अन्ये भारतीयाः समाहिताः सन्ति। लंडन नगरे आयोज्यमाने विश्व टीम ब्लिट्ज चैंपियनशिप इत्येतस्याः प्रतियोगितायाः उपान्त्यचक्रीय द्वन्द्वस्य द्वितीये चरणे भारतस्य दिव्या देशमुखः अद्भुतं प्रदर्शनं कृत्वा जयं प्राप्तवती। दिव्या तावत् प्रतियोगितायाः द्वितीये क्रमे विश्वस्य शीर्षस्तरीयां क्रीडिकां हो यिफान इत्येतां पराजितवती। दिव्या देशमुखस्य एताम् उपलब्धिमालक्ष्य प्रधानमंत्री नरेंद्र मोदी शुभकामनाः प्रकाशितवान्। प्रधानमंत्री मोदी एक्स इत्याख्ये सञ्जालपटले लिखितवान् यत् लंडन नगरे आयोज्यमाने विश्व टीम ब्लिट्ज चैंपियनशिप इत्येतस्याः प्रतियोगितायाः उपान्त्यचक्रीय द्वन्द्वस्य द्वितीये चरणे विश्वस्य शीर्षस्तरीयां क्रीडिकां हो यिफान इत्येतां पराजितवत्यै दिव्या देशमुख इत्येतस्यै वर्धापनानि। तदीया सफलता तदीय धैर्यं दृढसंकल्पं च दर्शयति। एषा सफलता उदीयमानान् चतुरंगक्रीडकान् अपि प्रेरयति। तदीय भविष्यगतेभ्यः प्रयासेभ्यः शुभकामनाः। विदेशवार्तायाम् इस्राएल ईरान देशयोः मध्ये संघर्षः तीव्रतरः जायमानः अस्ति। तावत् संयुक्तराज्यामेरिकायाः भूमिका निर्णये ट्रम्प इत्येतस्य संशयभावः अपि दृष्टिगतः अस्ति। ट्रम्प इत्येषः उक्तवान् यत् सप्ताहद्वये निर्णयं ग्रहीष्यति। ईरान देशेन तावत् कथितं यत् तृतीयपक्षस्य हस्तक्षेपमुद्दिश्य त्वरितं कार्याचरणं करिष्यते इति। विगत 5 वर्षाणाम् अनन्तरम् अद्यारभ्य सिक्किम प्रदेशात् कैलाश मानसरोवर यात्रा समारभते। तत्र यात्रार्थं सर्वाः सज्जताः सम्पन्नाः जाताः। राज्यपालः ओम प्रकाश माथुरः नाथुला दर्रे इत्येतस्मात् क्षेत्रात् यात्रायै हरितध्वजं प्रदर्शितवान्। एतस्मिन् वर्षे सिक्किम प्रदेशस्य नाथुला स्थलात् कैलाश मानसरोवरस्य यात्रायै आहत्य 10 दलानि गच्छन्ति इति सूच्यते। श्वः अन्ताराष्ट्रीय योग दिवसः अस्ति। अन्ताराष्ट्रीय योग दिवसम् आलक्ष्य देशे जगति च महान् उत्साहः दृश्यते। योगाभ्यासाय एकत्रिताः जनाः तत्र सन्ति। प्रधानमन्त्रिणः मोदिनः उपस्थितौ श्वः विशाखापट्टनम स्थले तावत् मुख्यः कार्यक्रमः आयोजितः स्यात्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।